give first chance to Sushila Bagini because she has been requesting from that day itself. Sushila Bagini, you can chant. You can send me WhatsApp. You want her mail ID? After the class. Okay. After the class. Sushila Bagini. After her study class. Namaskaram. You can chant. நமஸ்காரம் கொஞ்சம் தொண்ட கராபா இருக்கு பரவாயில்ல சொல்லிட்டேன் சொல்றேன் சதுர்த்த பாதக மாது சம்பந்தே பிரத்யயாஹ கிரியா சமபிஹாரே லோட் லோட்டோ ஹி ஸ்வவாச தத்வமோ சமுச்சயேன்ய தரஸ்யாம் यथा विध्यनुप्रयोगः पूर्वेऽस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः लिङर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे से से न से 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 कसेनध्यै अध्यैन् कध्यै कध्यैन् शध्यै शध्यैन तवै तवेन तवेनः त्रयै रोहिष्यै अव्यथिष्यै दृशे विखे च शकि नमुल्कमुदौ ईश्वरे तोऽसौ असुनौ कृत्यार्थे तवै केन केन्यत्वनः अवचक्षे च भावलक्षणे स्थेन् क्री वदि चरिः तमि जनिभ्यस्तोसुन् सृपि त्रिदोः कसुन् अलं अलं खल्वो प्रतिषेधयो प्राचां क्त्वा उदीचामाङ्गो व्यतिहारे परावर योगे च समानकर्तृकयोः पूर्वकाले आभीक्ष्णे नमुच्च प्रयज्ञनाकाङ्क्षे विभाषाग्रे प्रथम रूपेषु कर्मण्याक्रोशे क्रियः कमि स्वादुमि नभुल् अन्यथैवं कथमिथम् इत्थं सु सिद्धा प्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने कर्मणि ऋषिविदो सान्ते यावति पिण्डजीवोः चर्मोदरयोः वर्षप्रमाण ऊलोपश्चास्यान्यतरस्यां चेले नो प्रेः निमूलसमूलयोः कषः शुष्कचूर्णरुक्षेषु पिशः अमूलाजीवेषु हन् क्रीं ग्रहः करणे हनः स्नेहने विश विषः हस्ते वहोः स्वे कुशः अधिकरणे बन्धः संज्ञायां तत्रोर्जीव पुरुषयोर्नशि बहोः मूर्खे शुषिपूर्वो शुषिपूर्वो उपमाने कर्मणि च प्रशादिषु यथा विध्यन् प्रयोगः उपयुच्छस्तृतीयायां हिंसात्मानां च समानकर्मकाणां सप्तम्यां चोपपीड उदघर्षः समासप्तौ समासक्तौ प्रमाणे च अपादाने परीतायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः अस्य त्रिषो क्रियान्तरे कालेषु नाम्नादि नाम्यादिशिग्रहोः अव्यये यथाभिप्रेताख्याने क्रियः त्वा नमूलम् तिर्यञ्चपवर्गे स्वाङ्गे तस्य प्रत्यये कृभ्योः नाधार्थप्रत्यये च्यर्थे तूष्णीभुवः यस् एनिथिङ्ग्
Next class you can continue. 16. Okay, thank you. Namaskara. Namaskara. Next, Varun Aditya Nanduri. Namaskara, Mahadeya. Prathama sutra tyah vaktum ichhami. Astu, vadatu. अथ पाणिनीय सूत्र पाठेति अध्याय चतुर्थः पादः धातु संबंधे प्रत्ययाः क्रिया समभियारे लोट लोटो हिस्सो वाच तद्धमोः समुच्चयेन तरस्याम तथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्य वचनस्य छन्दसि लुङ् लङ् लटः लिङर्थे लेट उपसंवादय उपसंवादाशङ्कयोश्च तुमर्थे सेन सेङ्से कसेन अध्यय अध्ययिं गध्यैकध्ययिन् शुद्ध्यै शुद्ध्यैन् तवै तवेन् तवेनः प्रियैरोहृष्यै अव्यथृष्यै दृशैमुख्ये च शकिणमुल्कौनौ ईश्वरे तोऽसुन् कसुनो कृत्यार्थे तवैकेन्यत्वनः अवचक्षे च भावलक्षणे स्थेन् कृञ्जदचरि हुतविजनेभ्यस्तोऽसुन् श्रीविदृदोः कसुन् अलङ्खल्वोह्रेधयोः प्राचाङ्क्त्वा दीचां माङ्गो वीतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले अभीक्ष्णेण मुल्च अयद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे क्ण्यः खमु च स्वादमिणमुल् अन्यथैवं कथमित्थं सुसिद्धा प्रयोगश्चेत् यथा तथा योरसूय प्रतिवचने कर्मणि दृशु विदोसाकल्ये यावति विन्दजीवोः चर्मोदरयोः पूरेः हर्षप्रमाणमूलो पश्चास्यान्यतरस्यां चेलेक्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिषः सम्मूलाकृतजीवेषु हङ्कृङ्ग्रहः कर्णे हनः स्नेहदे पिषः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायां कर्त्रोर्जीवपुरुषयोर्न शिवहोः ऊर्ध्वेषु शिपूरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समानकर्मकाणां सप्तम्यां चोपपीडरुधकर्षः समासक्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च पदिपदिस्कन्धां व्याप्यमाना सेव्यमानयोः अस्य दिदृशो क्रियान्तरे कालेषु नाम्न्यातिशिग्रहोः अव्यये यथाभिप्रेताख्याने क्रियस्त्वाणमुलौ तिर्यच्छपवर्गे स्वाङ्गे तस्प्रत्यये गर्भोः नाधार्थप्रत्यये च्यर्थे तावदेव. वेरि गुड्, सम्यक् उक्तम्. धन्यवादः. महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. येन धौतागिरपुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं तस्मै पाणिनये नमः. स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः. को ब्राह्मणेभ्यश्वमस्तु नित्यं लोकाः समस्ताः सुखिनः भवन्तु. सर्वेभ्यः राम राम राम. नमस्कारः.